नमस्कारः। ईपीजी पाठशालायां भवतां समेषां पुनरेकवारं स्वागतम्। अहमस्मि श्यामदेवमिश्रः। अहं नवदेहलीस्थ राष्ट्रीयसंस्कृतसंस्थाने ज्योतिषशास्त्रे वरिष्ठसहायकाचार्योऽस्मि। सम्प्रति ग्रहप्रभेदं पठामः। मित्राणि, गते प्रथमे पाठे भवद्भिः राशिस्वरूपं राशिप्रभेदविषये च ज्ञानं लब्धं। मित्राणि, भवता ज्ञातं यत् वराहमिहिरेण रचितस्य बृहज्जातकमिति ग्रन्थस्य किं प्रयोजनं वर्तते, अथ च तत्र अध्यायानां व्यवस्था कथम् अस्ति। तदनन्तरं भवता राशीनां स्वरूपविषये ज्ञानं लब्धं, राशीनां पर्यायसंज्ञाः, चरस्थिर इत्यादि भेदाः, ततः दिनबल रात्रिबल पृष्ठोदय समोदय इत्यादि राशीनां विविध स्वरूपं, तदनन्तरं राशीनां षड्वर्गविषये ज्ञानं लब्धं। सम्प्रति अस्मिन् पाठे यानि पाठ्यांशतत्त्वानि सन्ति तानि मुख्यतया एवं सन्ति। कालपुरुषस्य आत्मादिविभागः, ग्रहाणां पर्यायबोधकाः शब्दाः, ग्रहाणां विभिन्नानि स्वरूपाणि च। एतानि तु मुख्यतया पाठ्यांशतत्त्वानि सन्ति। तदर्थं के विषयाः अध्यस्यन्ते तदपि एकवारं पश्यामः। तत्र कालपुरुषस्य आत्मादिविभागः, ग्रहाणां पर्यायबोधकसंज्ञाः, तेषां विविधानि नामानि, वर्णज्ञानार्थं तेषां चक्रं, तदतिरिच्य तेषां स्वामिनः, ग्रहाणां नपुंसकादिसंज्ञा, पुरुषादिविभागः इति एते विषयाः भवद्भिः अस्मिन् पाठे अध्येष्यन्ते। मित्राणि, महाकालोऽयं विराट्सदृशः अस्ति। नास्य आरम्भकालः अस्ति न च अस्य अवसानकालः, परन्तु शास्त्रे या गणना अस्ति सा च व्यावहारिकी। कालस्य लघुरूपात्मकात् प्राणात् आरभ्य ब्रह्मवर्षं यावत् गणना ज्योतिषशास्त्रे क्रियते एव। एतस्मिन् सन्दर्भे सूर्यसिद्धान्तकारः नवविधकालमानानां व्यवस्थां करोति। सः वदति, ब्राह्मं दिव्यं तथा पितृं प्राजापत्यं च गौरवं सौरं च सावनं च आन्द्रम् आर्क्षं मानानि वै नव इति। अर्थात् ब्राह्ममानं, दिव्यमानं, पित्र्यमानं, प्राजापत्यमानं, गौरवमानं, सावनमानं, सौरमानं, चान्द्रमानं, नाक्षत्रमानम् इति एवं क्रमेण नवविधकालमानानि भवन्ति। अयं कालः तु गमनशीला एव। कालस्य प्रकृतेः अध्येतारः प्रकृतेः गमनशीलतां ज्ञात्वा ज्योतिष्मतां ग्रहपिण्डानां बहुविधगतिमतां स्वरूपम् अवगत्य मानवः कस्मिंश्चित् निष्कर्षे आशक्नुवन्ति यत् अस्य चराचरजगतः जडचेतन सर्वेषां प्राणिनां भविष्यनिर्णेतुं किञ्चित् उपायं लब्ध्वा एतज्ज्ञानं विश्वकल्याणार्थं प्रकटीकृतः। कालः प्रायः गमनशीलः अस्ति। कालः अपरिमितः अस्ति। मानवबुद्धिभिः परमात्मनः ईदृशं स्वरूपं नावगन्तुं शक्यते। तथापि परमात्मनः कृपया एव महाकालस्य स्वरूपं प्रदर्शितम् आचार्यैः। तेषां महाकालानां ग्रहादिमाध्यमेन अङ्गरूपेण विभाजनं क्रियते। तत्र कालस्य अयमात्मा रविः इति। तर्हि कालपुरुषस्य स्व आत्मादिविभागं पश्यामः तावत्। महाकालपुरुषस्य आत्मा रविः, मनः चन्द्रः, भौमः बलं, बुधः वाणी, गुरुः ज्ञानं, शुक्रः सुखं तथा शनिः कालपुरुषस्य दुःखस्वरूपं भवति। तथा राष्ट्ररूपेषु सूर्यचन्द्रौ राजानौ, भौमः सेनापतिः, बुधः युवराजः, गुरुशुक्रौ सचिवौ, शनिः प्रेष्यः सेवकः अङ्गरक्षकः वा इति उच्यते। ये विषयाः उक्ताः तेषां विषयाणां ज्ञानं तत्तद् ग्रहमाध्यमेन भवति। अर्थात् तेषां बोधकः द्योतकः वा ता एव ग्रहाः भविष्यन्ति। एतेषां प्रयोगः जातकस्य कुण्डल्यां ग्रहस्थितिवशात् करणीयः। विषयेऽस्मिन् सारावल्याम् उच्यते कल्याणवर्म महोदयेन। आत्मादयो गगनगैः बलिभिः बलवत्तराः दुर्बलैः दुर्बलाः ज्ञेयाः विपरीतः शनिः स्मृतः। आत्मादयः ये सूर्यादिग्रहाः सन्ति ते गगनगैः अर्थात ग्रहैः बलिभिः
यदा एते ग्रहाः बलिनः भवन्ति तदा एतैः बलिभिः ग्रहैः एते आत्मादयः विभागाः बलवत्तराः भवन्ति। एवं यदा एते ग्रहाः निर्बलाः दुर्बलाः वा भवन्ति तदा एतैः दुर्बलैः ग्रहैः आत्मादयः विभागः दुर्बलः भवति। अर्थात् जन्मकाले सूर्यादिग्रहाः बलयुक्ताः स्युः तदा जातकस्यापि आत्मादयः बलिनः भविष्यन्ति। यदि जन्मकुण्डल्यां सूर्यादिग्रहाः निर्बलाः भवेयुः तदा आत्मादीन्यपि दुर्बलानि अवगन्तव्यानि। परन्तु शनिग्रहस्य विपरीतं फलं ज्ञेयम्। अर्थात् शनिः यदा दुर्बलः भवति तर्हि तस्य सः स्वकीयं फलम् अधिकतया ददाति। कीदृशं फलम् अधिकतया ददाति? स्वस्य अशुभं फलं सः अधिकतया ददाति। किन्तु यदा सः सबलः भवति तदा स्वस्य फलम् अल्पमेव ददाति। तर्हि स्वस्य अल्पं फलं ददाति अर्थात् स्वस्य अशुभं फलम् अल्पं ददाति इति शनेः विपरीतं फलम् इति कथनस्य अयम् आशयः भवति। ग्रहाणां पर्यायबोधकाः शब्दाः। सूर्यः हेलिसंज्ञकः, चन्द्रस्य शीतरश्मिसंज्ञा, इन्दुपुत्रो बुधः सः हेम्नः विज्ञः बोधनः इत्यादिभिः युक्तः, अवनिभुः तस्य अपत्यः आवनेयः भौमः स च आरः वक्रः क्रूरदृक् इति एताः भौमस्य संज्ञाः भवन्ति। सूर्यपुत्रः अर्थात् शनिः तस्य सौरः कोणः मन्दः असितः इति एताः संज्ञाः सन्ति। बृहस्पतिः स एव अंगिरा सुरगुरुः वचसां पतिः ईज्यः इति एताभिः संज्ञाभिः अपि उच्यते। शुक्रः भार्गवः भृगुः भृगुसुतः सितः आस्फुजित् इति एताभिः संज्ञाभिः व्यवह्रियते। राहुः स्वर्भानुः स एव तमः अगुः अर्थात् न विद्यते गावो रश्मयो यस्य सः अरश्मिः इत्यर्थः राहुः। असुरः दैत्यः वा एताः राहोः संज्ञाः। केतुः अस्य शिखी इति संज्ञा। बृहज्जातके अस्मिन् विषये इदं पद्यं प्राप्यते। हेलिसूर्यश्चन्द्रमाशीतरश्मिर्हेम्नो विज्ञो बोधनश्चेन्तु पुत्रः आरो वक्रः क्रूरदृक् चावनेयः कोणो मन्दः सूर्यपुत्रोऽसितश्च। जीवोऽङ्गिराः सुरगुरुः वचसां पतिज्यः शुक्रो भृगुर्भृगुसुतः सित आस्फुजिच्च राहुस्तमो गुरसुरश्च शिखीतकेतुः पर्यायमन्यमुपलभ्य वदेच्च लोकात्। इतरेभ्यः शास्त्रेभ्यः अन्यानि पर्यायवाचि नामानि दृष्ट्वा ततः ग्रहाणां संज्ञाविशेषाः वक्तव्याः। एवं क्रमेण एतेषां सूर्यादिग्रहाणां पर्यायबोधकाः ये शब्दाः तेषां विषये एकवारं विस्तरेण ज्ञानं कुर्मः। तत्र आदौ सूर्यः। सूर्यस्य कृते हेलिः भानुमान् दीप्तरश्मिः चण्डांशुः भास्करः अहस्करः तपनः इति पर्यायवाचिशब्दाः उपलभ्यन्ते। एवमेव चन्द्रमसः अब्जः सोमः शीतरश्मिः शीतांशुः मृगाङ्कः इति एते पर्यायवाचिशब्दाः। मंगलस्य भौमः आरः वक्रः आवनेयः कुजः क्रूरः लोहितांगः पापी क्रूरदृक् इति। बुधस्य पर्यायवाचिशब्दाः वित् ज्ञ सौम्यः बोधनः चन्द्रपुत्रः चान्द्रिः शान्तः श्यामगात्रः अतिदीर्घः। बृहस्पतेः संज्ञां पश्यामः। जीवः अंगिरा देवगुरुः प्रशान्तः वाचस्पतिः ईज्यः त्रिदिवेशवन्द्यः। शुक्रस्य पुनः संज्ञां पश्यन्तु। भृगुः उशना भार्गवसूनुः काणः कविः दैत्यगुरुः सितः आस्फुजित्। शनेः छायात्मजः पंगुः यमः अर्कपुत्रः कोणः असितः सौरिः नीलः मंदश्च। राहोः क्रूरः कृशांगः कपिलाक्षः दीर्घः तमः असुरः अगुः सैंहिकेयः स्वरभानुः विधुन्तुदः एवं केतोः शिखी ध्वजश्च इति उपर्युक्तक्रमेण ग्रहाणां पर्यायबोधकाः शब्दाः भवद्भिः ज्ञाताः। सम्प्रति एतेषाम् आङ्ग्लादिभाषासु नामानि बोधकचक्रं पश्यन्तु एकवारं। तत्र सूर्यस्य कृते
आङ्ग्लभाषायां सन् इति उच्यते, अथ च फारसी भाषायां शम्स् आफ्ताब् इति। चन्द्रस्य कृते मून् आङ्ग्लभाषायाम् एवं फारसी भाषायां कमर्। मङ्गलस्य कृते आङ्ग्लभाषायां मार्स् एवं फारसी भाषायां मिर्रीख्। बुधस्य कृते आङ्ग्लभाषायां मर्करी एवं फारसी भाषायाम् उत्तरद्। गुरोः कृते आङ्ग्लभाषायां संज्ञा वर्तते जुपिटर् एवं फारसी नाम वर्तते तस्य मुस्तदी। शुक्रस्य आङ्ग्लनाम वीनस् एवं फारसी नाम जुलही। शनेः आङ्ग्लनाम सैटर्न एवं फारसी नाम जुहल तथा राहोः आङ्ग्लनाम ड्रैगन्स हेड अथवा असेंडिंग नोड एवं फारसी भाषायां रास तथा केतोः कृते फारसी भाषायां जेनब एवं आङ्ग्लभाषायां ड्रैगन्स टेल अथवा असेंडिंग नोड इति। इतरासु भाषासु अपि एतेषां ग्रहाणां विविधाः संज्ञाः उपलभ्यन्ते। संज्ञानन्तरं ग्रहाणां वर्णविषये ज्ञानं कुर्मः। कस्य ग्रहस्य कः वर्णः? यस्य ग्रहस्य यः वर्णः कुण्डल्यां सः ग्रहः लग्नेशः भवेत् अथवा लग्नकारकः भवेत् अथवा बली यदि स्यात् तर्हि तस्य जातकस्य सः वर्णः भवति, अर्थात् तद्वर्णवान् सः जातकः भविष्यति इत्यपि वक्तुं शक्यते। तर्हि ग्रहाणां वर्णान् कथं वदति वराहमिहिरः इति पश्यन्तु। रक्तश्यामो भास्करो गौर इन्दुर्नात्युच्चाङ्गो रक्तगौरश्च वक्रः। दूर्वाश्यामोऽज्ञो गुरुर्गौरगात्रश्यामश्शुक्रो भास्करः कृष्णदेहः इति। सूर्यस्य वर्णः किमुच्यते? पाटलीपुष्पसदृशः रक्तश्यामः। चन्द्रस्य गौरवर्णः। मङ्गलस्य वर्णः उच्यते कमलपत्रवर्णसदृशः, किन्तु तदतिरिच्य मङ्गलस्य स्वरूपविषये उच्यते कि मङ्गलः न तु अति लघु भवति न तु अति दीर्घः भवति। दूर्वादलश्यामलः बुधः। बुधस्य वर्णः श्यामवर्णः भवति, दूर्वादलसदृशः भवति। बृहस्पतेः गौरशरीरयुक्तः पुरुषः बृहस्पतेः भवति। शुक्रस्य वर्णः श्याममिश्रितवर्णः। शनेः कृष्णवर्णः। एतस्य प्रयोजनम् इदमस्ति यत् जन्मकाले सर्वेषां ग्रहाणां ये ग्रहाः अधिकबलिनः भवन्ति तादृशः वर्णः शरीरस्य अथ च तादृशमेव स्वरूपं तस्य जातकस्य वक्तव्यम्। ग्रहाणां वर्णज्ञानार्थं चक्रमपि अस्माभिः लिखितमस्ति, तद्भवता एकवारं द्रष्टव्यं। पुनः ग्रहाणां वर्णस्वामी ज्ञानम्। एतावता तु गौर इत्यादि वर्णाः उक्ताः, सम्प्रति ताम्रादिवर्णाः सूर्यादीनां कथं भवन्ति इति पश्यन्तु। तत्र उच्यते सूर्यः ताम्रवर्णस्य स्वामी भवति, अनेन चन्द्रादिग्रहाणामपि वर्णस्वामिनः भवन्ति। चन्द्रस्य वर्णः शुक्लः रजतः, भौमस्य वर्णः अत्यधिकः रक्तः, बुधस्य हरितवर्णः, बृहस्पतेः पीतवर्णः, शुक्रस्य विचित्रवर्णः एवं शनेः कृष्णवर्णः भवति। सम्प्रति सूर्यादिग्रहाणां देवविषये ज्ञानं कुर्मः। तत्र अग्निः सूर्यस्य देवता सूर्यग्रहस्य, आपः चन्द्रस्य, कार्तिकेयः मङ्गलस्य, विष्णुः बुधस्य, इन्द्रः गुरोः, शुक्रस्य देवता इन्द्राणी एवं शनेः ब्रह्मा। एवं सूर्यादिग्रहाणाम् एते देवाः सन्ति। एतेषां प्रयोजनं किं? वस्तुतः ग्रहाणां पूजादिकार्येषु उक्तदेवानां पूजनं कर्तव्यं, तदा सम्यक् फलम् एते ग्रहाः ददति। ग्रहशान्ति कालेपि न केवलं ग्रहाणां जपादिकं करणीयं, प्रत्युत एतेषां ये देवाः उक्ताः तद्देवसम्बन्धी मन्त्रजपः अपि विधेयः। तदतिरिच्य पूर्वादिदिक्षु ग्रहाः कथं बलिनः भवन्ति, कः ग्रहः कस्याः दिशः स्वामिनः इति सम्प्रति उच्यते। तत् पश्यन्तु। क्रमेण रविः, शुक्रः, भौमः, राहुः, शनिः, चन्द्रः, बुधः, गुरुश्च एते पूर्वादिदिशां स्वामिनः भवन्ति। यथा पूर्वस्य रविः, अग्निकोणस्य शुक्रः, दक्षिणस्य मङ्गलः, नैऋत्यस्य राहुः, पश्चिमस्य शनिः, वायव्यस्य चन्द्रमा, उत्तरस्य बुधः, ईशानस्य बृहस्पतिश्च स्वामिनः भवन्ति। एतस्य प्रयोजनं जन्मकाले केन्द्रस्थाने ग्रहेषु बलिनः ग्रहाः ये सन्ति तस्यामेव दिक्षु सूतिकायाः गृहद्वारम् इत्यादि कथनीयम्। एवं हृतनष्टादिषु ग्रहबलात् चौरादीनां ज्ञानमपि एवं प्रकारेण करणीयम्। अर्थात् यस्मिन् काले
यद्वस्तु हृतं तस्मिन् काले प्रश्नकुण्डल्यां केन्द्रस्थाः ग्रहाः ये बलिनः सन्ति तस्य दिक्षु चौरादि इत्यस्य गमनं वक्तव्यं। तथा ग्रहवर्णानुसारं चौरस्य वर्णः कथनीयः। अत्र वर्णेन ब्राह्मणक्षत्रियादि एवञ्च रक्तश्वेतादि वर्णः ज्ञातव्यः। सारावल्यां विषयेऽस्मिन् इदं श्लोकम् उपलभ्यते। ताम्रसित रक्त हरित कपीत विचित्र सिताइनादीनां पावक जलग्रह केशव शक्र शची वेधसत्पतयः पूर्वादिग्रह देवास्तन्मन्त्रैः समभिपूज्यतामाशां कनक गज वाहनादीन् प्राप्नोति नृपोरितः शीघ्रम् इति। सम्प्रति ग्रहाणां नपुंसकादि संज्ञाः। बुधः शनिः इमौ द्वौ ग्रहौ नपुंसकौ स्तः। शुक्र चंद्रौ स्त्रीग्रहौ एवं अवशिष्टाः अर्थात सूर्यः मंगलः बृहस्पतिः एते त्रयः ग्रहाः पुरुषसंज्ञकाः भवन्ति। ग्रहाणां पुरुष स्त्री नपुंसक संज्ञा ज्ञानानन्तरम् एतेषु ग्रहेषु कः ग्रहः कस्य तत्त्वस्य स्वामी भवति इति उच्यते। कस्य तत्त्वस्य अर्थात् पञ्चतत्त्वानि भवन्ति अग्निः पृथिवी आकाशः आपः वायुश्च इति। तर्हि एतेषां पञ्चतत्त्वानां स्वामिनः के इति जिज्ञास्यते सति उच्यते यत् क्रमशः भौमः अग्नितत्त्वस्य, बुधः पृथ्वीतत्त्वस्य, गुरुः आकाशतत्त्वस्य, शुक्रः जलतत्त्वस्य एवं शनिः वायुतत्त्वस्य स्वामी भवति। अत्र व्यवहारे यदा जातकस्य शुभग्रहस्य दशादिशुभसमयः आगच्छति तदा ग्रहस्य तत्त्वैः सह जातकस्य अभ्युदयो भवति। तथा हृदवस्तुज्ञानाय प्रश्नलग्नात् चौरस्य स्त्री पुरुष नपुंसकादि ज्ञानं तथा जाति धर्मादिषु ज्ञानं क्रियते। अनेन प्रकारेण फलादेशार्थम् एतेषां विषयाणाम् उपयोगः करणीयः। सम्प्रति सूर्यादिग्रहाणां ब्राह्मणादिवर्णाः विप्रादितः शुक्रगुरु कुजार्कौ शशि बुधश्चेत्यसिदोऽन्त्यजानां चन्द्रार्कजीवा ग्यसितौ कुजार्की यथाक्रमं सत्वरजस्तमांसि इति। प्रस्तुत श्लोके बृहज्जातके विप्रादिवर्णस्य ज्ञानं तथा सत्वरजादिगुणस्यापि ज्ञानं भवति। तद्यथा गुरुशुक्रयोः विप्रवर्णः भवति अर्थात् एतौ द्वौ विप्रसंज्ञकौ विप्रवर्णौ भवतः। भौमसूर्ययोः क्षत्रियवर्णः भवति। चंद्रबुधयोः वैश्यवर्णः एवं शनैश्चरः शूद्रवर्णस्य स्वामी भवति। अनेनैव चंद्रगुरुसूर्याः एते त्रयः सत्वगुणद्योतकाः भवन्ति। एवं अर्थात् यस्य कुण्डल्यां चन्द्रस्य अथवा गुरोः अथवा सूर्यस्य प्राधान्यं भवति सः जातकः सत्वगुणोपेतः भवति अर्थात् सः सात्विकः भवति। बुधशुक्रयोः रजोगुणप्रधानं भवति अर्थात् यस्य कुण्डल्यां बुध अथवा शुक्रः बली भवति सः राजसिकः अधिकः भवति। एवञ्च भौमः एवं शनिः एतौ द्वौ तमोगुणप्रधानौ अर्थात् यस्य कुण्डल्याम् एतयोः अन्यतरस्य यदि प्राधान्यं स्यात् तर्हि सः जातकः तमोगुणवान् इत्यपि वक्तुं शक्यते। अर्थात् येषु ग्रहेषु ये गुणप्रधानाः सन्ति तं गुणं प्रयच्छन्ति जातके ते बलिनः ग्रहाः। एतस्य प्रयोगः पूर्वविधिना एव करणीयः। अत्र विशेषः अयमस्ति यत् जन्मकाले यस्य ग्रहस्य त्रिंशांशे रविः स्यात् तेन गुणेन युक्तः सः जातकः वक्तव्यः इत्यपि उच्यते जातकग्रन्थेषु। सम्प्रति ग्रहाणां स्वरूपविषये ज्ञानं कुर्मः। एतावता तु अस्माभिः ग्रहाणां देवादिविषये वर्णादिविषये ज्ञानं कृतं। सम्प्रति प्रत्येकं ग्रहस्य किं स्वरूपम् इति एकैकशः एकैकं ग्रहं आदाय तज्ज्ञानं कुर्मः। तत्र सर्वादौ सूर्यस्य स्वरूपं पश्यामः। बृहज्जातके सूर्यस्य स्वरूपम् एवम् अभाषि वराहमिहिराचार्येण मधुपिङ्गलदृक् चतुरस्रतनुः पित्तप्रकृतिः सविताल्पकचः। सम्प्रति सूर्यादिग्रहाणां स्वरूपं मित्राणि एतावता भवद्भिः सूर्यादिग्रहाणां वर्ण धातु सत्त्वादिगुणविषये ज्ञानं लब्धं। सम्प्रति एकैकस्य ग्रहस्य किं स्वरूपम् इति ज्ञानं क्रियते। तत्र सर्वादौ सूर्यस्य स्वरूपं पश्यन्तु। सूर्यविषये उक्तं वर्तते यत् अयं मधुसदृशः पीतनेत्रः चतुरस्रतनुः पित्तप्रकृतिः विरलकेशः भवति। इदं सूर्यस्य स्वरूपम् उच्यते। तदर्थं बृहज्जातककारेणापि उक्तं किं
मधुपिङ्गलदृक्चतुरस्रतनुः पित्तप्रकृतिः सविताल्पकचः इति। अर्थात अयं सविता अल्पकचः भवति, अल्पकेशवान् भवति, पित्तप्रकृतिः भवति, चतुरस्रतनुः भवति एवं मधुपिङ्गलदृष्टिः तस्य भवति। तदतिरिच्य चन्द्रस्य स्वरूपं यदा एकवारं पश्यामश्चेत् दुर्बलः वृत्ताकारशरीरः, बहुवातकफप्रकृतिः, मेधावी, कोमलभाषी, शुभदृक्, दर्शनीयः चन्द्रस्य स्वरूपं भवति। तत् बृहज्जातके किम् उच्यते? तनुवृत्ततनुर्बहुवातकफः प्राज्ञश्च शशि मृदुवाक् शुभदृक्। अयं मृदुवाक् भवति, मधुरं वक्ति सः। अथ च शुभदृक्, सुदृष्टिः अस्य चन्द्रस्य उच्यते। अथ च अयं वृत्ततनुः, वृत्ताकारशरीरवान् भवति चन्द्रस्य स्वरूपं। तदतिरिच्य मङ्गलबुधयोः स्वरूपं किमुच्यते? मङ्गलस्य स्वरूपम् उक्तम्, अयं तरुणः भवति, क्रूरदृक् भवति, उदारचित्तम् अस्ति, पित्तप्रकृतिः, सुचपलः, अतीव अस्थिरचित्तः, कृशमध्यः तनूदरः भवति अयं मङ्गलः। एतानि स्वरूपाणि सन्ति अङ्गारकस्य। बुधस्य स्वरूपं पश्यन्तु, श्लिष्टवाक्, नित्यं परिहासशीलः, पित्त मारुत कफ प्रकृति अर्थात त्रिदोषात्मकः सः भवति। अयं स्वभावः बुधस्य। तद् बृहज्जातके अस्मिन् विषये श्लोकः वर्तते, क्रूरदृक् तरुणमूर्तिरुदारः पैत्तिकः सुचपलः कृशमध्यः। क्रूरदृक् भवति अयं मङ्गलः, अथ च उदारः अस्ति, पैत्तिकः भवति, पित्तप्रकृतिः अर्थात् तस्य मङ्गलस्य स्वरूपम्। एवं अयं सुचपलः, अतीव चञ्चलः भवति। नाम यस्य कुण्डल्यां मङ्गलस्य प्रभावः भवति नु सः एतादृशः भवति। एवं बुधस्य किं स्वरूपम् उक्तं? श्लिष्टवाक्, अथ च किं? सततहासरुचिर्ज्ञः, पित्तमारुतकफप्रकृतिश्च इति बुधस्य स्वरूपम्। गुरुशुक्रयोः स्वरूपं किम् उच्यते? बृहत्तनुः पिङ्गलमूर्धजेक्षणो, बृहस्पतिः श्रेष्ठमतिः कफात्मकः, भृगु सुखी कान्तवपुः सुलोचनः, कफानिलात्मा सितवक्रमूर्धजः इति। अत्र गुरोः शुक्रस्य च स्वरूपम् उक्तं वर्तते। तत्र आदौ गुरोः स्वरूपं बृहत्तनुः, अयं बृहत्तनुः भवति, बृहत् शरीरवान् गुरुः भवति। पिङ्गलमूर्धजेक्षणः, कपिलकेशी, अथ च पिङ्गलनयनः, अयं गुरुः भवति। अथ च श्रेष्ठमतिः कफात्मजः, कफप्रकृतिकः भवति गुरुः। तदनन्तरं कान्तवपुः सुलोचनः, सुन्दरदृष्टिवान् शुक्रः भवति। अथ च कफप्रकृतिकः, वातप्रकृतिकः। एवं शुक्रस्य विषये उच्यते यत् वक्रमूर्धजः, वक्रकेशी अयं शुक्रः भवति। कुञ्चितकेशाः अस्य शुक्रस्य भवन्ति। सम्प्रति शनेः स्वरूपं किम्? शनेः स्वरूपम् उच्यते बृहज्जातके, मन्दोलसः कपिलदृक् कृशदीर्घगात्रः स्थूलद्विजः परुषरोमकचोनिलात्मा। अयं मन्दः अलसः भवति, आलस्ययुक्तः भवति, कपिलदृष्टिः अस्ति, कृशः भवति, दीर्घगात्रः अयम् अस्ति, अथ च परुषरोमकचः, अथ च अनिलात्मा वातप्रकृतिकः मङ्गलः भवति। अन्ते शरीरे ये धातवः भवन्ति तेषां धातूनां के ग्रहाः स्वामिनः इति पश्यन्तु। तत्र उच्यते स्नायवस्थ्यसृक्त्वगतशक्रवसे च मज्जा मन्दार्कचन्द्रबुधशुक्रसुरेज्य भौमाः। वस्तुतः यथा पिण्डे तथा ब्रह्माण्डे इति वचनेन ये अस्माकं शरीरे कफ पित्त वात प्रकृतिः मेद मज्जा स्नायु इत्यादि धातवः सन्ति तेषां द्योतकोऽपि एते ग्रहाः एव। अर्थात ग्रहानुसारेण जातकस्य शरीराकृतिः गुणाः च भविष्यन्ति। अत्र धातुद्योतकाः ग्रहाः यथा शनैश्चरः स्नायुसारः, स्नायु इत्यस्य कारकः कः? शनिः। सूर्यः अस्थिसारः, अस्थ्नः कारकः सूर्यः। चन्द्रः रुधिरस्य, बुधः चर्मणः, शुक्रः वीर्यस्य, बृहस्पतिः मेदस्य, भौमः मज्जायाः कारकः भवति। अत्र प्रश्नः समागच्छति यत् ग्रहाणां स्वरूपवर्णनस्य का आवश्यकता? तत्प्रत्युत्तरं भवति यत् ग्रहाणां स्वरूपज्ञानेनैव जातकस्य स्वरूपं ज्ञातुं शक्यते। वरामिहिरेण लघुजातके उच्यते यत् कुर्वन्ति जन्मसमये निजमेव रूपम्, अर्थात् ग्रहाः स्वस्थित्यनुसारं जातकस्य स्वरूपगुणम् इत्यादि सर्वेषां निर्माणं कुर्वन्ति। अत्र विशेषमिदं जन्मकाले लग्ननवांशः तथा यः ग्रहाः बलिनः सन्ति
ये ग्रहाः तेषामेव जातके गुणधर्म आगच्छन्ति। ग्रहाणां धातुरसचक्रं दृष्ट्वा भवता अस्य विषये सम्यक्तया ज्ञानं कर्तुं शक्यते। रोगज्ञानाय इदं चक्रं महत् सहायकं भवति। अर्थात् यस्य ग्रहस्य दशा प्रचलति सः यदि दोषयुक्तः स्यात् तदा तेषामेव धातुसारे रोगः भवति। एवं गोचरेपि ग्रहाः दोषयुक्ताः भवेयुः तथा अपि तेषां ग्रहाणामेव रोगाः भवन्ति। विषयसङ्ग्रहः। मित्राणि एतावता यदधीतं तस्य सङ्ग्रहणं क्रियते। यथा लोके जनाः नयनाभ्याम् उचितानुचितमार्गस्य निर्णयं कुर्वन्ति, अवलोकनं कुर्वन्ति, तथैव ज्योतिषशास्त्रस्य अध्ययनेन कस्मै कार्याय कः कालः समुचितः कश्च अनुचितः इत्यस्य ज्ञानं कुर्वन्ति। अतः एव इदं कालविधानशास्त्रमिति उच्यते। तमपि वर्तते वेदा हि यज्ञार्थम् अभिप्रवृत्ताः कालानुपूर्वा विहितास्तु यज्ञा तस्मादिदं कालविधानशास्त्रं यो ज्योतिषं वेद स वेदविज्ञान्। इत्थम् अस्य ज्योतिषशास्त्रस्य अतिमहत्त्वं दरीदृश्यते सर्वत्र। ज्योतिषशास्त्रेऽस्मिन् भवता सम्प्रति ग्रहाणां विषये सम्यक्तया ज्ञानम् अकारि। तत्र ग्रहाणां पर्यायशब्दाः, ग्रहाणां वर्णाः, ग्रहाणां देवाः इति एते ग्रहाणां धातवः इति एते बहवः विषयाः भृशं परिचर्चिताः भवद्भिः। इत्थं मन्ये यद् अस्य पाठस्य अध्ययनेन ग्रहाणां विषये सर्वं ज्ञानं स्फुटतरं भवतां समेषां स्यात् इति शं धन्यवादाः।